वृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम्। एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वनाम कलुषा कतिवा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्सस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरमधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित् नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्याम्
किं नाम दुर्लभमिह त्रिपुराधिवासे माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम् भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम् ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतम् सौख्यं तनोति सरसीरुहसम्भवादे कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वनामकलुषा कतिवा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनम् कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्सस्मृतो यमभटाभिभवं
आश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति। कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम्। हन्ते तरेष्वपि मनसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु। त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव। लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित्। नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासे। माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम्। भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम्। ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे। कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि
किं मनसि भाग्यवतां जनानाम्। एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे। सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य। ईशत्वनाम कलुषा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति। लब्ध्वा सकृत्त्रिपुरसुन्दरी तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। त्वत्सस्मृतो यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः। हन्तुः पुरमधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य। सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति। कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः। आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम्। हन्तेतरेष्वपि मनासि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु। त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव। लक्षेषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित्। नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाख्यां किं नाम दुर्लभमिह त्रिपुराधिवासे। माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्
त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कशोणम् भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम्। ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे। कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम्। एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य। ईशत्वनामकलुषा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति। लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। त्वत्सस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः। हन्तुः पुरमधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य। सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रम्
वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकयत्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्ते तरेष्वपि मनसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्रिपुरसुन्दरि मां कदाचित् नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासे माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम् भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम् ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वनामक
वर्षा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुन्दरी तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्सस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरमधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित् नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाख्यां किं नाम दुर्लभमिह त्रिपुराधिवासे माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वत्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो
परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम् भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम् ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वनाम कलुषा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनम् कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्सस्मृतो यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरमधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरां
लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित्। नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासे। माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम्। भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम्। ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ते। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे। कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम्। एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे। सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य। ईशत्वनाम कलुषा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति। लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा
कविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति। कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकयत्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम्। हन्ते तरेष्वपि मनसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु। त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव। लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्रिपुरसुन्दरि मां कदाचित्। नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासे। माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम्। भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम्। ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे। कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पाद
सरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वनामकलुषा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्सस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरमधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्षेषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित् नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासे माला किरीटमदवारणमाननीया तां सेवते वसुमती
वशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम् भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामतार्त्रम्। ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे। कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम्। एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य। ईशत्वनामकलुषा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति। लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। त्वत्सस्मृतो यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः। हन्तुः पुरमधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य। सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं द्वे चामरे च महती वसुधां ददाति। कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोक
भक्तिभरितं त्वयि बद्धतृष्णम् हन्ते तरेष्वपि मनसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित् नूतनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासे माला किरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणम् भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोण